दशकं 80 शमन्तक उपाख्यानं முதல் ஸ்லோகம் மோக்ஷாப்தி 2-3 சாந்திரா ராகம் 4 யோகமாயை 5-6 சாந்திரா 7 மோக்ஷாப்தி 8-9-10-11 வரலும் மோக்ஷாப்தி தான். சத்ராஜிதஸ்வமதலுப்தவதர்க்கலப்தம் சத்ராஜிதஸ்வமதலுப்தவதர்க்கலப்தம் दिव्यं शमन्तकमणिं भगवन्नयाचीः दिव्यं शमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलतो विवोढुं तस्यात्मजां त्वयि रतां चलतो विवोढुं सत्राजितस्त्वमतलुब्धवदर्कलब्धं दिव्यं शमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुविवहन् प्राप मृगयाम् प्रसेनस्तद्भ्राता कलभुविवहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता कलभुविवहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंशुः सत्राजित् गिरमनुजनास्त्वां मणिहरं शशंशुः सत्राजित् गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणीनां दोषकणिका जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरो प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिकुहां प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिकुहां शशंशुः सत्राजित् गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरो प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिकुहाम् भवन्तमवितर्कयन् अतिवया स्वयं जाम्बवान् भवन्तमवितर्कयन् अतिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् विभो रघुपते हरे जय जय त्वं मुष्टिभिः विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं स्तव समर्चनं व्यथितभक्तचूडामणिः चिरं स्तव समर्चनं व्यथितभक्तचूडामणिः भवन्तमवितर्कयन् अतिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं स्तव समर्चनं व्यथितभक्तचूडामणिः बुद्ध्वा ततेन दत्तां नवरमणीं वरमणीं च परिगृह्णन् बुद्ध्वा ततेन दत्तां नवरमणीं वरमणीं च परिगृह्णन् अनुगृह्णन्नमुमागाः सपदि च सत्राजिते मणिं प्राताः अनुगृह्णन्नमुमागाः सपदि च सत्राजिते मणिं प्राताः बुद्ध्वा तेन दत्तां नवरमणीं वरमणीं च परिगृह्णन्
अनुगृह्णन् अमुमागाः सपदि च सत्राजिते मणिं प्रादाः तदनु सकलु व्रीलालोलो विलोल विलोचनां तदनु सकलु व्रीलालोलो विलोल विलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पितां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनाः तस्यैवाधान्मणिं गहनाशयः प्रमुदितमनास्तस्यैवाधान्मणिं गहनाशयः तदनु सकलु व्रीला लोलो विलोल विलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादान् मणिं गहनाशयः व्रीलाकुलां रमयति त्वयि सत्यभामां व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयात् कुरून् प्रयाते कौन्तेयदाह कथयात् कुरून् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्य हि गान्धिनेयकृतवर्मगिरा निपात्य सत्राजितं शततनुर्मणिहा जहार सत्राजितं शततनुर्मणिहा जहार व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयात् कुरून् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्य सत्राजितं शततनुर्मणिमा जहार शोकात् कुरूनुपगताम् अवलोक्य कान्तां शोकात् कुरूनुपगताम् अवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्त्वं हत्वा धृतं शतधनुं समहर्षयस्त्वं रत्नेश शङ्कैव मैथिलगेहमेत्य रत्नेश शङ्कैव मैथिलगेहमेत्य रामो गतां समशिशिक्षत दार्धराष्ट्रं रामो गतां समशिशिक्षत दार्धराष्ट्रं शोकात् कुरूनुपगताम् अवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्त्वं रत्नेश शङ्कैव मैथिलगेहमेत्य रामो गतां समशिशिक्षत दार्धराष्ट्रम् अक्रूरयेष भगवन् भवदिच्छयैव अक्रूरयेष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसां सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमना हृतवान् पुनस्त्वम् अक्रूरतो मणिमना हृतवान् पुनस्त्वं तस्यैव भूतिमुपदातुमिति ब्रुवन्ति तस्यैव भूतिमुपदातुमिति ब्रुवन्ति अक्रूरयेष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमना हृतवान् पुनस्त्वं तस्यैव भूतिमुपदातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयो भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयो तस्यैव का पथमतिः कथमीश जाता तस्यैव का पथमतिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं समयितुं भवता कृतैव गर्वं ध्रुवं समयितुं भवता कृतैव भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयो तस्यैव का पथमतिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तं यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवनेशपायाः भामाकुचान्तरशयः पवनेशपायाः यातं भयेन कृतवर्मयुतं पुनस्तं
आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतदरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवनेशपायाः. श्रीहरये नमः.